भी में अभिभवन पुरुष होता रहा, परंतु विपासग्रस्ताः वक्तारो भगवत सन्ति। अतएव मासिक वाक्यार्थ सभा न्याय व्याकरण वेदांत संस्कृत साहित्य योग आयुर्वेद ज्योतिषादि विषयेषु आयोजनीया इति मया प्रार्थिताः वर्गेडि महाभागाः। तेनैव कारणेन मतत्रय मीमांसा इत्यनेन विचारेण प्रारब्ध विद्वज्जनं मंडिता शोभमाना इयं वाक्यार्थसभा। तत्र आधुनिके संगणके युगे क्लिष्टानां वेदांत विचाराणां एवं तत्वार्थवाद विवाद चर्चादीनां पठनेन अध्ययनेन अध्यापनेन अनुष्ठानेन किं प्राप्तुं शक्यते, किं प्राप्तव्यम् अस्ति इति सर्वेभ्यो तत्र एवं शंका भाति एव, भक्तॄणां हृदि अपि सूक्ष्मतया भाति एव सा शंका। परन्तु सर्वेषां प्रोत्साहनाय, सर्वेषां बोधनाय, नो चेत् तेषां कार्यालय बद्धत्वात् बहवः तत्र वदन्तः सन्ति, श्रोतारः पठितारः प्रवेग विवेक चूडामणयः मानवकाः अपि पठन्तः सन्ति, परन्तु तेषां हृदि यदि पुस्तकानां लेखनं वा सभासु गौरवं वा एवं शास्त्राणां पोषणं वा इत्यादिकं सामान्यदृष्ट्या हृदि मत्वा बहवः प्रयतमानाः प्रवृत्तमानाः स्युः, परन्तु वास्तविकबुद्ध्या अनेन ज्ञानेन किं प्राप्नुमः, प्रत्यक्षं किं प्राप्नुमः, झटिति किं प्राप्नुमः, एवं बहुलाभकरं किमपि प्राप्नुमो वा नाम इत्यादिकं तत्र विचिन्त्यमाना एव सन्ति सर्वे जनाः। यथा अस्माकं लौकिकानां कार्याणां सिद्धये किं करणीयं, कथं करणीयम्, अस्माकम् अभीष्टसिद्ध्यर्थं क्रियमाणं कार्यं कथं तत् हस्तगतं भवेत्, तस्मिन् विषये अनेकाः अपायाः एवम् अपायानां कण्डन उपायाः इति बहवः विद्यन्ते। सामान्यविषयेपि गृहनिर्माणविषये वा पाकशास्त्रविषये वा यत्किमपि तद्भवेत्, परन्तु सर्वत्र साधन उपाय अपायवारण कार्यसिद्धि ग्रहण धरण योग्यतास्थापनादयः अङ्गीक्रियन्ते सर्वत्र सर्वैः। एवं सामान्यप्रत्यक्षास्पदानां विषयाणां शरीरे यः कोऽपि आमयो भवति चेत् शरीरस्य धरणम् अस्माभिः क्रियते अस्माकं शरीरे एव, परन्तु कञ्चन वैद्यम् अगतङ्कारं दृष्ट्वा किम् अभवत्, मयि किमर्थम् एवं प्रवहति प्रभवति इत्यादिकम् आपृच्य तेषाम् आज्ञापालनमेव अस्माभिः क्रियते। शरीरस्य अनुभूतिः पीडा वा औषधद्वारा प्राप्त रोगविमुक्तिर्वा अस्माभिः अनुभूयते, यद्यपि तस्य विषये मार्गदर्शनं उपायप्रदर्शनं क्षेमकरणञ्च अन्येन कश्चन तत्त्वज्ञेन क्रियते इति अस्माभिः अनुभूयते अयं विषयः। सामान्ये प्रत्यक्षास्पदे लौकिके विषये अन्येषां ज्ञानसम्पन्नानां तत्विषये कुशलानां तत्पराणां दीक्षितानां सन्नद्धानां अर्हता परिपूरितानां सहाय अस्माभिः अपेक्षते चेत् अद्रेश्य अग्राह्य अगोत्रम चक्षुश्रोत्रम् इत्यादिकं यद् उपनिषत्सु अस्माभिः अधीतोऽयं विषयः धियः वाचः अगोचरः आत्म मोक्ष परब्रह्म इत्यादि सर्वे पदार्थाः इन्द्रियातीताः, तादृशानां विषयाणां परिपूर्ण अवगाहनम् अनुष्ठानं प्राप्तिः केनचन विशिष्टसाधनेनैव प्राप्तुं शक्यते इति सिद्धान्तः। अतएव मतस्य आवश्यकता, मतशब्दस्य अर्थः कः, आवश्यकता एवम् अपायाः उपायाः नो चेत् औषधादयः, मनज्ञाने मन अवबोधने इति धातुतत्त्वम्। अत एव तत्त्वहितपुरुषार्थानां ज्ञातव्यानां विषयाणां पारस्पर्यं सम्बन्धादयः एवं प्राप्ति उपायाः तत्र प्राप्तिलक्षणञ्च प्राप्यलक्षणञ्च साधनलक्षणञ्च सिद्धिलक्षणञ्च
इति सर्वं तत्र समन्वयत्वेन अस्माभिः मतशब्देन अवगम्यते अनुष्ठीयते संप्राप्यते च। अतएव तत्वानि तत्र चित् अचित् ईश्वर इति अस्माकं विशिष्टाद्वैतनये श्री रामानुजाचार्ये अभिप्रियते तत्त्वत्रयमिति। एवं हितादयः प्राप्तिसाधनानि पुरुषार्थादयः सर्वे जानन्ति, पुरुषार्थादयः धर्मार्थकाममोक्षः। एवं मतस्य आवश्यकता अस्ति वा न वा इति काचन शङ्का अधुना जायते। मतद्वारा कलहः समुत्पद्यते, मतद्वारा तत्र विप्रतिपद्यन्ते जनाः, विप्रतिपन्नानां जनानां मध्ये कलहः सञ्जायते, एवं सङ्घः कदाचित् न जायते इति मतानां खण्डनम्, एवं नूतनमतस्य उत्पादनं कैश्चित् अभिप्रियते, सर्वेषां मतानां सङ्कलनं कैश्चित् अभिप्रियते, सर्वेषां मतानां समग्रखण्डनं कृत्वा निर्मतस्य सामाजिकस्य परिकल्पनं तत्र केचन जनाः परिकल्पमानाः सन्ति। तस्मिन् विषये मतस्य आवश्यकता का? आधुनिके समाजे अस्माकं यादृशी परिस्थितिः अधुना विद्यते तत्सर्वमपि परिशील्य मतस्य आवश्यकता अस्माभिः सम्पादितव्या, स्थापितव्या। एवं मतं विना परब्रह्मणः ब्रह्मविदाप्नोति परम् इति श्रुतिः। ऐहिकलोके विद्यमानानां धर्मार्थादिपुरुषाणां पुरुषार्थानामपि शास्त्रेषु उच्यते किल, सर्वेषां पुरुषार्थानां दाता परमात्मा एव, पुरुषोत्तम एव। तं विना स्वबुद्ध्या परिमितबुद्ध्या नो चेत् यान्त्रिकवैज्ञानिक उपायद्वारा यत्किमपि क्रियते न तु तत्र दीर्घबलाय दीर्घफलाय च प्लवाह्येते अदृढा यज्ञरूपा इत्युक्तम्। अत एव अदृढा यज्ञरूपा प्लवा एव वैज्ञानिक सामाजिक प्रभुत्वादि बहुत्र विद्यमानेषु उपायेषु ये ये विषयाः अङ्गीकार्याः अङ्गीकृताः आचरिता विद्यन्ते ते सर्वे कार्यक्रमाः अदृढा एव। अत एव या ब्रह्मविद् सा एव परम् आप्नोति, तद्धर्मविषये वा नो चेत् आर्थिकविषये वा सामाजिकवृद्धिविषये वा वैज्ञानिकप्रगतिविषये वा ब्रह्मज्ञानं विना सामान्यज्ञानेन यदद् अवाप्नोति तत्सत्सर्वम् उपायवेशास्पदम् अपाय एव। परिपूर्ण नित्य निष्कलङ्क निरवधिक सुखप्रदायकः ब्रह्म एव। अत एव ब्रह्मज्ञानेनैव निरन्तरसौख्यं लोकस्य लोकस्य कल्याणाय समाजस्य प्रगतये भवति इत्यर्थः। अत एव मतज्ञानं विना किञ्चित् सा तु अंशी, सर्वे इमे अंशभूताः, अंशीभूतस्य पुरुषोत्तमस्य परब्रह्मणः अनवधिक अतिशय असङ्ख्येय कल्याणगुणगणौघस्य ज्ञानं विना तस्य पुरुषकार तस्य अनुग्रहलवलेशवीक्षणं विना अंशीभूतानां लवलेशमात्रस्यापि सुखस्य सौख्यस्य ग्रहणं कर्तुं न सम्भाव्यते इति विषयः। ते मतज्ञानेन न केवलं सम्प्रदायस्य मतस्य समयस्य उपासनामार्गस्य प्रगतिः, सामान्यजनानां नैतिकमूल्यप्रशिक्षणं प्रारभ्य सामान्यज्ञानप्राप्तिपर्यन्तं तत्पर्यवसति ऐहिके, भगवद्ज्ञानप्राप्ति प्रारभ्य तस्मिन् विषये प्रारभ्य भगवत्प्राप्तिपर्यन्तं पर्यवसति आमुष्मिकविषये। ऐहिकविषये वा राज्यप्राप्तिर्वा स्वर्गप्राप्तिर्वा मोक्षप्राप्तिर्वा भगवत्कैङ्कर्यविषये वा आचार्यभागवतानां पूजनकैङ्कर्यादिविषयेषु वा यः कोऽपि भवतु पुरुषार्थः, परन्तु तत्र तत्र भगवन्तं विना न किमपि चलति इत्यर्थः। तेव मतस्य अपायाः कीदृशाः? अहङ्कारः, एवं मतेषु अवान्तरभेदाः, तेषु आधिक्यम्, एवं केषाञ्चन जनानां तिरस्कारः, केषाञ्चन जनानां पुरस्कारः, अस्थाने तिरस्कारः स्थाने पुरस्कारादयः इति मतान्तर अपायाः। तत्र मत अनुयायिनः विद्यन्ते, ये विद्यन्ते अधुना तैः परिकल्पिता सङ्कल्पिता उपायाः अपायाः विद्यन्ते। एवं मतान्तरग्रस्तानां
तत्र तेषां समरे परिकल्पिताः अपायाः विद्यन्ते इति मतस्य अपायाः मतांतरात् स्वमताच्च स्वमते प्रमुखानां स्थानादपि तस्य तस्य अपाय सूचना शंका अपाय अनुभूतिः अधुना अनुभूयते येन कारणेन संप्रदायस्य प्रगतिः प्रगतः अधुना तु नानुभूयते इति विषयः मतस्य अपायाः तस्मिन् विषये व्यामोह औषधं तु तत्र तत्त्वज्ञानमेव अतः एव वास्तविकतत्त्वज्ञानेन भावी शिक्षकानां एवं भावी भास्कराणां भावी आचार्याणां एवं भावी समाजेषु विद्यमानानां कृते यदि अस्माभिः बीजवपनं सद्धर्मस्य सज्जनधर्मस्य वास्तविक याथात्म्य तत्त्ववगाहनविषये यत्र वयमपि सुखी भवेम अस्मदीयाः सुखी भवन्ति अन्ये विद्यमानाः सकधर्मिनोपि अस्माभिः साकं तेऽपि सोदरत्वेन अत्र उषितुं शक्नुवन्ति तादृशी परिस्थितिः ज्ञानेन सम्पादनीया ज्ञानं विना साधनेन धर्मेन नियमेन एवं बलात्कारेण अन्यैः उपायैः यद्यदस्माभिः क्रियते तत्सर्वं हूतं भस्मनि अतः एव मतस्य आवश्यकता अधुना तु विद्यते मतद्वारा केनचन उक्तं मतद्वारा एव सर्वं सञ्जातं किमर्थं मतम् अधुना मया कथितं मतद्वारा यदिदानीं विनष्टमस्ति तस्य जीर्णोद्धरणाय मतमेव अप्रश्यं भवति मतं विना न अन्येन उपायेन तस्य जीर्णोद्धारणं कर्तुं शक्यते इति एवं कृते अस्माकं सम्प्रदाये अस्माकं भारतदेशे तु बाह्यकुदृष्टि इति मतद्विकस्थानं विद्यते स्थानानां वैविध्यं विद्यते तत्र एवं तत्र वेदस्य अङ्गीकारः अपौरुषेयत्व नित्यनिर्दोषत्वादि गुणैः समलङ्कृताः वेदाः प्रमाणानि इति यैः अङ्गीक्रियते ते सर्वे वैदिकाः वेदानाम् अङ्गीकारं विना ये तत्र तिरस्कुर्वन्ति वेदस्य प्रामाण्यं तादृशाः बाह्याः वेदान् अङ्गीकृत्यापि तस्मिन् विषये ब्रह्म जीव लोक साधन प्राप्त्यादि विषयेषु ये तत्र विभिन्नाः सन्ति ते सर्वे कुदृष्टयः इति मतखण्डनविषये विद्यते एवम् अस्माकं भारते राष्ट्रे चार्वाक एवम् आर्हत बौद्धेषु अपि सौत्रान्तिकमाध्यामिकवैभाषिकयोगाचार नैयायिकवैशेषिकसाङ्ख्ययोगपाशुपत भाट्टप्रभाकर एवं वेदान्तीनां दर्शने अपि अद्वैत द्वैत विशिष्टाद्वैत द्वैताद्वैत भावाद्वैत शुद्धाद्वैत अचिन्त्यभेदाभेद एवं श्रीकण्ठद्वारा शैवविशिष्टाद्वैत मतोपि मतमपि तत्र प्रारब्धम् विद्यते तस्य कण्ठनमपि सञ्जातं श्रीकण्ठसमालोचनग्रन्थद्वारा शैवविशिष्टाद्वैतसमयः सम्प्रदायोपि तत्र केनचन आविष्कृतः श्रीकण्ठनाम्ना एवं तत्र बहवः सम्प्रदायाः उच्यन्ते तत्र प्रमुखेषु सम्प्रदायेषु तत्र मतत्रयसमीक्षा इति अद्वैतद्वैत विशिष्टाद्वैतसम्प्रदायानां परिशीलनम् आचार्यवर्यैः अधुना अत्र कारितं तद्वयं तु श्रुतवन्त एव पुनः पुनः चर्वितचर्वचर्वण पिष्टपेषणवत् न वक्तुमिच्छामि परन्तु एतादृशैः कार्यक्रमैः वास्तविकतया अत्रत्यानां कृते तत्रत्यानां कृते दूरस्थानां कृते विमुखानां कृते किं कार्यं कथम् इतः परं गन्तव्यम् इत्यादिकम् अस्माभिः परिशील्य किञ्चित् कर्तव्यं तत्तु भाषणद्वारा भवेत् प्रकाशनद्वारा भवेत् एवम् ऐकान्तिक आचार्यशिष्य उच्चारण अनुच्चारण अध्यापन अध्ययनद्वारापि भवेत् यः कोऽपि उपायः मार्गः परन्तु इतः परं किं कार्यम् इत्यस्मिन् विषये पञ्चदशनिमिषाभ्यन्तरे वयं किञ्चित् व्यवहर्तुम् इच्छामः अनन्तरं मतानां कृते मया कथितं वायुविना किमपि न वक्तुं शक्यते मया द्वैतीनां कृते वायुः प्रत्यक्षं ब्रह्मासि वा न वा मम कृते तु प्रत्यक्षेण अनुभूयते वातशीतानुकूलतया साकं बीजनद्वयम् अपेक्षते मम पुरस्तात् आनुकूल्यं कल्पयामः एवम् अद्वैत द्वैत विशिष्टाद्वैतसमयः
विद्युत विजयन चेत् हस्तविजयमस्ति वा हस्तविजयं यदा प्रारब्धं सरस्वती सेवां करोति न न न नैव मन्तव्यं यदा पुस्तकस्य बीजनसेवा प्रारब्धा तदानीमेव विनष्टा जाता विद्या पत्रिका स्वीकर्तुं शक्यते वास्तव सरस्वती అదే లేదు అది వద్ద చెప్తాను క్యాలెండర్ అద్వైత విషయ అది किञ्चित् अहं वक्तुम् इच्छामि अद्वैतशब्दविषये अद्वैतशब्दः अद्वैतभावः अद्वैतमतम् अद्वैतप्रसिद्धिः सर्वे अत्रत्याः अद्वैतशब्देनैव इति तत्र वैदेशिकानां ग्रन्थः अस्माभिः पठ्यते फिलासफि वेदान्तः इति शब्दमात्रेण पर्यायत्वेन अत्र अद्वैतमेव जानन्ति ते तादृशं प्रामुख्यम् अद्वैतशब्दस्य प्रसिद्धिरूपेण अस्माभिः दृश्यते दरीदृश्यते ग्रन्थेषु व्यवहारेषु एवम् अद्वैतभावः अन्यः अद्वैतशब्दः सामान्य अद्वैतशब्दः विद्यते किल एवम् अद्वैतभावः बहुषु प्रकरणेषु बहुत्र बहुधा दृश्यते एवं सामान्यतया अद्वैतभावः तत्र यस्य द्वितीयो न विद्यते सा तु अद्वितीयः अद्वैतस्य स्थानं तदपि भवितुमर्हति निःसमाभ्यधिकः एवम् उपनिषत्सु उद्घोष्यते न तत् समाभ्यश्चधिकश्च दृश्यते इति यत् निःसमाभ्यधिकः तस्मिन् विषये अपि अद्वैतशब्दस्य प्रयोगः कर्तुं शक्यते अनन्तरं प्रेमाधिक्यभावेन अद्वैतत्वं तु भावयितुं शक्यते च प्रेमाधिक्येन यत् तत्र सामान्यरूपे जनाः जल्पन्तस्सन्ति देहं तु द्वयमुच्यते परन्तु आत्मा तु एक एव इत्यादिकं यत् यैः प्रलभ्यते प्रजल्प्यते च एवं प्रेमाधिक्यभावेन औपचारिकभावेनापि अद्वैतस्य प्रयोगः दृश्यते अद्वैतस्य प्रयोगः औपचारिकभावेन एवं प्रेमाधिक्यप्रकरणेषु एवं तु अत्र अन्यत्र ఏం చేయాలి మీరు వదలండి ఇది ప్రేమాధిక్య పారస్పర్య భావే అత్ర అద్వైతత్వం తత్ర భాతి ఏవ పారస్పర్య ఏవ ఔపచారిక ప్రయోగేపి అద్వైతస్య ప్రయోగ దృశ్యతే ఏవం శాస్త్ర దృష్ట్యా ఉపదేశో వామదేవత్ ఇతి తత్ర బ్రహ్మసూత్రే విద్యతే యతః అహం మనురభవం అహం సూర్యోభవమితి శాస్త్రదృష్ట్యా యత్ర శ్రీవైష్ణవవిహిష్టాద్వైతసంప్రదాయస్య ప్రధాన ప్రతితంత్రం తత్ర విద్యతే శరీర ప్రతిపాదక వాచకానాం శబ్దానాం శరీరపర్యంత పర్యవసనమితి గృహమిదం దృఢం విద్యతే ఇత్యుచ్యతే చేత్ తద్గృహస్య స్థూలం స్వరూపమేవ తత్ర ద్యోతేతి గృహం దృఢమితి చేత్ తత్ర నిర్మితం ఇదం భవనం దృఢం విద్యతే శోభనం విద్యతే ఇది వక్తుం శక్యతే ఆంగ్లభాషాయాం అపి వ్యవహరతే ద హౌస్ ఈజ్ హ్యాపీ ద హోల్ హౌస్ ఈజ్ హ్యాపీ తస్మిన్ ప్రకరణే యస్య అచేతన పదార్థస్య ఆనందాదయః నైవోపపద్యంతే తస్మిన్ ప్రకరణే తస్య గృహే నివసమానాః యే సంతి చేతన పదార్థాః తేషాం ద్యోతనం తేషాం ఉపపత్తిః తత్ర అంగీక్రియతే इत्युक्ते सामान्यतया तत्तत् प्रकरणम् अनुसृत्य यत्र यत्र अहं शब्दस्य अहं कृशोऽस्मि स्थूलोऽस्मि इत्यादि व्यवहारेषु अहं शब्दः शरीरवाचकः अहं जानामि अहं तत्र मोदे वयं मोदामहे इत्यादि प्रकरणेषु आनन्दादिगुणाः न सम्भाव्यन्ते प्राकृते शरीरे इति तस्मात्
तत्र शरीरांतर्यामिनं जीवात्मानं तत्र भाति द्योदेति स शब्दः। एवं यस्मिन् प्रकरणे अहं सूर्योभवं मनुरोभम इत्यादि प्रकरणेषु सर्वलोकसृष्टित्वं सर्वांतर्यामित्वं सर्वव्याप्तित्वं इत्यादि गुणाः परब्रह्मणि एव उपपद्यन्ते इत्यतः तस्मिन् प्रकरणे अहं शब्दवाच्यः पुरुषोत्तमः जीवस्य अन्तर्यामी एव। एवं केषुचित् प्रकरणेषु केषुचित् प्रकरणेषु देहं केषुचित् प्रकरणेषु देहिनं केषुचित् प्रकरणेषु सर्वदेहिनं सर्वशरीरिणं सर्वव्यापकं भगवन्तं तत्र प्राप्नुवन्ति इवे शब्दाः। अत एव अद्वैतविषये वयमपि अद्वैतभावम् अङ्गीकुर्मः यथा द्वैतिनः अङ्गीकुर्वन्ति, परन्तु तत्र प्रकरणावसरः अस्माभिः मन्तव्यः कुत्र तत्प्रयुज्यते केन भावेन अङ्गीक्रियते इति तत्र विज्ञेयः अस्माभिः। अत एव तस्मिन् प्रकरणे अद्वैतचेतनाचेतनविशिष्टस्य ब्रह्मणः अद्वैतम् इति विशिष्टाद्वैतशब्दस्य व्युत्पत्तिः विशिष्टाद्वैतसम्प्रदाये। अद्वैतं तु अङ्गीक्रियते, परन्तु तत्तु न तु निर्विशेषचिन्मात्र स्वेतरसमस्तवस्तु शून्यब्रह्मणः अद्वैतं सजातीय विजातीय स्वगतभेदसहित चेतनाचेतनविशिष्टपुरुषोत्तमस्य ब्रह्मणः अद्वैतम् इति। ब्रह्मशब्देन च स्वभावतो निरस्तनिखिलदोषः अनवधिकादिशी असङ्ख्येयकल्याणगुणगणः पुरुषोत्तमो अभिधीयते इति श्रीभाष्ये। एवम् अद्वैतशब्दे तत्र बहवः तत्र मोहिताः सन्ति। अद्वैतश्चेत् तत्र एवम् अद्वैतसिद्धान्ते एव अस्माकं सम्प्रदाये अद्वैतभावः अङ्गीक्रियते, परन्तु अद्वैतमते या अङ्गीकृतः सम्प्रदायः निर्विशेषचिन्मात्रब्रह्मवाद जगन्मित्यात्ववाद एवं तत्त्वमसि अयमात्मा अहं ब्रह्मास्मि अयमात्मा ब्रह्म प्रज्ञानं ब्रह्म इति महावाक्यानां अनुसंधान एवं अनुष्ठान चिंतनात्मक प्रक्रियया मुक्तिं प्राप्तुं शक्नोमि इति भावः तत्र अन्येभ्यः अन्यैः मतस्थापकैः बहुवारं खण्डितोऽस्ति। एवं अद्वैत इति अद्वैतसम्प्रदाये यः विषयः प्रतिपादितः तस्य विषयस्य या दृष्टिः शंकराचार्य तत् प्रागपि औडुलोमि इति केषाञ्चन आचार्याणां मतं व्यासार्यैः उदाह्रियते ब्रह्मसूत्रे। एवम् औडुलोमि गोविन्दभगवत्पादः एवं माण्डुक्योपनिषत् कारिकां प्रारभ्य अद्वैतमतम् इति तेषां मते यः भावः यो अर्थः अद्वैतविषये अङ्गीकृतः सा अर्थ एव निराकृतः अन्यैः, न तु अद्वैतस्य समग्र अद्वैतस्य भावस्य खण्डनम्। अद्वैतभावः अद्वैतार्थः अङ्गीक्रियते सर्वत्र, परन्तु येन भावेन शङ्कराचार्यप्रभृतिभिः मायावादिभिः कथितः सा विषयः सा भाव एव अस्माभिः दूरीकृतः। अत एव अधुना अस्मिन् एकस्मिन् दिने अस्मिन्नेव सम्मेलने वेदान्तविषये केचन तु तत्र प्रविभिक्षूणां कृते एवं प्रविष्ठानां कृते बालकानां कृते पण्डितानां कृते इति तत्र बहुधा विद्धा जनास्सन्ति। सर्वेषां कृते एकस्मिन् दिने एव येषां संस्कृतभाषायां परिचयोऽपि नास्ति तादृशानां तु बधिरमूकसंवादवत् एव भवति एतादृशाः प्रसङ्गालयः। संस्कृतभाषाविषये पण्डितापि ते भवेयुः येषां वेदान्तपारिभाषिक वेदान्तव्यवहारविषये परिचयो नास्ति तादृशामपि सुखसंवादवत् एव। ये किमपि ज्ञातुं न इच्छन्ति तादृशानां विषये अयं घोषः समुद्रघोषवत्। अत एव आङ्ग्लभाषायां विलिख्य वारं वारं यदि अनुवर्तते चेत् एतादृशाः प्रसङ्गाः अधुना तु तत्र कन्यावस्थायां विद्यते वाक्यार्थसभा, अधुना तु वधू भवेत् सुमङ्गली भवेत् पतिव्रता सुचरित्रा भवेत् अनन्तरं तु फलदायिनी पयस्वती घृतमती मधुमती भवेत् तदनन्तरं,
अधुना तु अस्माभिः कश्चन विषयः प्रतिपादिष्यते तदेव तत्र अस्माभिः यदि अनुवर्तते क्रमशः किमर्थम् एवं एवम् अनुवर्तते चेत् सर्वे फलसमन्विताः भवेयुः एवं केनचन पृष्टं मया तत्त्वज्ञानेन किम् अस्माभिः प्राप्यते गुरुसेवा क्रियते भगवत्सेवा क्रियते त्रिकोणगतिरिति तस्य नाम भक्तिः गुरुः एवं तत्त्वज्ञानम् इति त्रिकोणगतिरस्ति सद्गुरोप्राप्तिः एवं तत्त्वज्ञानसम्पत्तिः भक्तिप्राप्तिश्च ईश्वरस्य निर्व्याज कटाक्षबलेन वा सौहार्दबलेन वा भवति यदि ईश्वरस्य लवलेशसौहार्दम् अस्मासु विद्यते फलिष्यति चेत् तदनन्तरं सद्गुरोः प्राप्तिर्भविष्यति सद्गुरोप्राप्त्यनन्तरं तत्त्वज्ञानं भवति तत्त्वज्ञानप्राप्त्यनन्तरं निष्प्रत्यूहतया निःसंशयात्मकभक्ति निरवधिकी भक्ति अस्माभिः कर्तुं शक्यते इति काचन गतिः येषु तत्त्वज्ञानपिपासा विद्यते सा पिपासा सद्गुरुं प्रापयिष्यति येषु तत्र दाहो विद्यते तापो विद्यते सद्गुरुः अस्माभिः सेवितव्यः तद्विज्ञानार्थं सगुरुमेवाभिगच्छेत् इति श्रुतिः एवं तत्त्वज्ञानस्य रुचिः ईश्वरस्य सौहार्दात् येषु तत्र भाति तादृशाः सद्गुरुं प्राप्नुवन्ति झटिति सद्गुरुप्राप्त्यनन्तरं तत्त्वज्ञाने ते परिमिलिताः भवेयुः अनन्तरं येषु भक्ति विद्यते ते सद्गुरुं प्राप्नुवन्ति सद्गुरुद्वारा तत्त्वज्ञानं प्राप्नुवन्ति च इति तत्र पारस्पर्यं विद्यते त्रिकोणगतिरिति तस्य नाम तत्त्वज्ञानेन भक्तिः भक्त्या गुरुप्राप्तिः एवं गुरुणा तत्र गुरुणा दत्तं तत्त्वज्ञानं गुरुप्रसादिततत्त्वज्ञानेन निरवधिकभक्तिप्राप्तिः इति तत्र कुत्रचित् सम्प्राप्य कुत्रचित् सम्प्राप्य तद्द्वारा इतरेषां साधनानां प्राप्तिः क्रमशः अस्माभिः स्वीकर्तुं शक्यते इति तत्र विषयः अत एव तत्त्वज्ञानं विना यदि अनुदितः संशय विपर्यय अर्थात् अज्ञान अन्यथा ज्ञान विपरीतज्ञानं येषां पूर्वजन्मपुण्यद्वारा संस्कारद्वारा शुचीनां श्रीमतां गेः केचन विजायन्ते तादृशानां विषये पूर्वपुण्यबलेन ईषद्बलेन ते सुसंस्कृताः भवेयुः तादृशानां विषये किञ्चित् तत्र भक्तिज्ञानादिकं विद्यते एव परन्तु समग्रतया अविच्छिन्नतया तत् प्राप्तव्यं चेत् अज्ञान अन्यताज्ञानविपरीतज्ञानानां खण्डनं तत्र आवश्यकं भवति ज्ञानसाधनेनैव तस्य खण्डनं भवति येन द्वारेण निःसंशयात्मकज्ञानं भवति भगवति परिपूर्णप्रेम भगवदनुभूतिविषयेपि निष्प्रत्यूहतया अस्माभिः अनुभोक्तुं शक्यते अत एव तत्त्वज्ञानं विना या भक्तिं कुर्यात् तादृशस्य भक्तिः खण्डिता विच्छिन्नयुक्ता भवेत् इति शास्त्रवर्याणाम् अभिप्रायः अत एव तत्त्वज्ञानं विना भक्तिरपि न भाति यदि गुरुर्विद्यते गुरोः अनुग्रहस्य फलनायपि अस्माकं तत्त्वज्ञान अनुष्ठानादयः तत्र अपेक्षन्ते इति यथा पक्षद्विकं विद्यते पतङ्गस्य तद्वत् ज्ञान अनुष्ठानं विना सद्गुरुं प्राप्योपि सा प्राप्य प्राप्त्वापि प्राप्योपि सा विनष्टो भवेत् भक्तिं प्राप्योपि स तु विलीनो भवेत् सद्गुरुं प्राप्योपि सः विनष्टो भवेत् अत एव तत्त्वज्ञानस्य आवश्यकता विद्यते शास्त्रेषु उक्तं तं तं नियमो आस्थाय प्रकृत्यानियता स्वया इति भगवद्गीतासु साक्षात् भगवता श्रीगीताचार्येण उक्तं देवताभक्तिविषये सात्विका राजसा तामसा इति आचार्यवर्यैः अधुना कथितम् एवं सात्विकबुद्धिग्रस्ताः तेषां भोजन भजन पूजन अनुष्ठान सहवास मिलन सङ्कलन तेषां बुद्धि दीक्षा प्रयोग प्रचार प्रवृत्तिविषयेषु तत्र सत्त्वग्रस्ताः सत्त्वगुणसम्पन्नाः सात्विकमार्गे ते गच्छेयुः तमप्रवृत्ताः मध्ये एव तिष्ठन्ति अधो गच्छन्ति तामसः इति तस्मिन्नेव गीताशास्त्रे कथितं किल एवं न तु केवलदेवतात्मकविषये तत्त्वज्ञानविषयेपि प्रवेशः
नैपुण्यं वैमुख्यं परित्यागः मतांतरपरिष्वङ्गः अस्थिरता सामरस्यम् इत्यादि भावाः त्रैगुण्यजालेन कल्पिताः भगवत्संकल्पादिना। यदि कश्चन तत्र मध्वसंप्रदाय अनुयायी भवेत् केषाञ्चन हरिपादाकार ऊर्ध्वमुद्राणां धरणं क्रियते त्रियकुण्डरं तत्र ध्रियते न किमपि ध्रियते अन्येन एते सर्वे तत्र खण्डनमण्डनं कुर्वाणः बहवः बहुविधाः जनाः सन्ति म्लेच्छाः सन्ति विविधाचारसम्पन्नाः सन्ति सर्वं भगवत्सङ्कल्पं भगवदधीनमेव इति तत्र शास्त्रवर्यैः उक्तम् एवं भगवता प्रमाणीकृतं गीताशास्त्रे न तु देवताभक्तिविषये मतानाम् अनुष्ठानविषये च सामान्यविषये आहारादिकं प्रारभ्य आहारो वा आहारादिकं शरीरस्य आहारादिकं प्रारभ्य आत्मनः आहारः आत्मसाक्षात्कारपर्यन्तं तत्सर्वं तेषां त्रैगुण्यजालेन भगवता भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया इति कथितं किल तद्वद्विद्य अत एव न बुद्धिभेदं जनयेत् इति कथितं। परन्तु ये ये तत्र जिज्ञासवस्सन्ति पिपटिषवः विविधषवस्सन्ति तादृशानां तद्वक्तव्यमेव। खण्डनं कुत्रचित् कर्तव्यं कुत्रचित् न कार्यम्। यदि तत्र अज्ञातारस्सन्ति ये तत्र अर्धपक्वाः अपक्वाः सन्ति तादृशानां विषये बोधनं वा खण्डनं वा न कार्यं। वयं तत्र खण्डिता भवेम शिरःखण्डिता भवेम। अत एव परिपक्वानां विषये तु कार्यमेव। अत एव बहवः वादविवादखण्डनमण्डनात्मकग्रन्थाः बहवः कृताः शतदूषणी शतभूषणी श्रीभाष्यं शिवार्कमणिदीपिका वेदान्तकौस्तुभग्रन्थः इति बहवः ग्रन्थाः आधुनिके अपि बहवः ग्रन्थाः एवं विशिष्टाद्वैतविजयग्रन्थः सप्तविधानुपपत्तिपरीक्षा सप्तविधानुपपत्तिनिरूपणम् इति तत्र अद्वैतविशिष्टवैदीनां परस्परखण्डनमण्डनग्रन्थः तत्र अधुना एव मन्ये विंशतिसंवत्सरे संवत्सरेभ्यः प्राग् प्रकाशितोऽयं ग्रन्थः सच्चासभा अपि सञ्जाता चनपुर्याम्। एवं शृङ्गेरी तत्र शङ्कराचार्यभक्तसभाद्वारा अद्वैतद्वैतमतस्य खण्डनग्रन्थः कश्चन विरचितः श्रीमच्छङ्करभगवत्पादानाम् आर्जवं श्रीमदानन्दतीर्थानां सारहलञ्च इति ग्रन्थः विरचितः तत् प्रायशः पठित इति मन्ये। मयि तु बहवः ग्रन्थाः एतादृशाः एवम् अद्वैतिनां मध्येपि मूलविद्यानिरासः विषये तु चर्चा सञ्जाता एवं मण्डनमिश्रवाचस्पतिमिश्राणां काले समकालीनाः तेषां मतम् एवं मधुसूदनसरस्वती इति भक्तिमतं तदनन्तरम् आगतम् इति प्राक् शङ्कर सशङ्कर शङ्करानन्तर इति मतत्रिकं सम्प्रदायत्रिकं तत्र सञ्जातम् अद्वैतमतेपि। एवं वेदान्तिकदेश लोकदेशिक इति अष्टादशभेदाः सञ्जाताः एवं निम्बार्ग वल्लभ स्वामिनारायण। परन्तु पुष्पाणां विविधानां वर्णसंयुक्तानां पुष्पाणाम् अनुभूतिः अस्माभिः सानन्दं क्रियते तद्वत् ज्ञानस्य विकास एव न तु व्यक्तिदूषणविषये। तेषां ज्ञानगतिः यादृशी भवति भगवत्सङ्कल्पेन तेषाम् अनादिवासनया येन मार्गेण तत् प्रचलति तदनुसृत्य एव तेषां भावः साक्षात्कारः दृष्टिः इत्यादयः पतन्ति प्रवहन्ति च तद्वारा तेषां बोधनं वा ग्रन्थलेखनं वा शास्त्रविस्तारं वा क्रियते। अत एव भगवत्सङ्कल्परूपेण तेषां त्रैगुण्यजालात्मकचेष्टारूपेण ज्ञानानां वैविध्यभावेन लोके बहुविधाः जनाः सन्ति न एकेन मार्गेण सर्वे बद्धाः भवेयुः न एकेन आहारेण सर्वे तृप्ताः भवेयुः। बहूनां जनानां रसनानुगुणम् आहारादिभेदकं विद्यते यतः बहवः जनाः विद्यन्ते सोपानवत् तेषां क्रमशः ज्ञानं प्राप्य सम्प्राप्य तेषां तत्र उच्छगतिः अथवा श्रेष्ठा गति तत्र प्राप्तव्या। अत एव भगवता निर्मितोऽयं कार्यक्रमः यत् तेषां यथामति किञ्चित् ज्ञात्वा यथाशक्तिं कृत्वा च यथामति विज्ञाय यथाशक्ति तत्र अनुष्ठानादिकं कृत्वा क्रमशः ते ऊर्ध्वं गच्छेयुः इति भगवता सङ्कल्पितोऽयं कार्यक्रमः। अत एव बहवः खण्डनमण्डग्रन्थाः आसन् अधुना तु न तु तत्त्वज्ञानेन परिपूरिताः तत्त्वज्ञानेन तृप्ताः तत्त्वज्ञानविविधशवः अतीव अङ्गुलिमेया एव दृश्यन्ते। अद्वैतं विद्यन्ते चेत् तेषाम् अद्वैतशब्देन आकृष्टाः नो चेत् आचार्यैः आकृष्टाः विशिष्टाद्वैतशब्दश्चेत् ते अपि आकृष्टाः एव।
तत्रापि साधन त्रिकं प्रतिपाद्यते आकर्षण एवं मितदृष्टि नोचेत परिमित दृष्टि एवं परंपरा मम पितृवर्याः एवं आसन् अतएव अहम तस्मिन् संप्रदाये अधुना तु प्रविष्टोस्मि इति परंपरागत मार्गः अनन्तरं तु द्वितीयः आकर्षण आकर्षण बलेन सर्वे इतस्ततः ब्रह्माणा सन्ति बहवः अनन्तरं परिमित दृष्ट्या मया न चिन्तितं किमपि न चर्चितं न तु विवादवादादयः संजाताः परन्तु मम परिमित दृष्ट्या एवं अनुमीयते मया अहं तत्र अनुष्ठानं करोमि न किमपि तस्य परिवर्तनं संजायते न कर्तुं शक्नोमि इति केषाञ्चन मतम् एवं केषाञ्चन परम्परागतानां एवं आकृष्टानां जनानां एवं केषाञ्चन जनानां यदि तेषां परिमितदृष्टिः यावती विद्यते तदनुसृत्य ते तत्र गच्छन्तः सन्ति येषां विषये गुणत्रयं विद्यते ते एव वक्तव्याः ते एव श्रोतव्याः ते एव बोधितव्याः ते एव अङ्गीकार्याः इति येषां तु तत्र इच्छा विद्यते अभिरुचिः विद्यते येषां ग्रहणसामर्थ्यं विद्यते येषां समर्पणभावो विद्यते तेषु अस्माकं सम्प्रदायस्य निर्धारणं वा तत्र संस्थापनं वा कर्तुं शक्यते इच्छा भवेत् इच्छानन्तरं तत् सामर्थ्यं भवेत् ग्रहणशक्तिर्भवेत् समर्पणभावो भवेत् परिवर्तनमिति कन्वर्षन् इति अधुना अभिधीयते किल तत्र केषाञ्चन सम्प्रदायानाम् अभिप्रायः न साङ्कर्यं कार्यमिति यदि तत्र नूतनप्रविष्टानां कृते तत्र प्रतिबन्धकात्मकदृष्टिः क्रियते ज्वरास्तुरसम्प्रदायो विद्यते किल तत्र कोऽपि न तत्र प्रविष्टो भवेत् तेषां किञ्चित् तेषाम् अभिप्रायः यः कोऽपि अन्यः आगच्छेत् चेत् अस्माकम् आचार्यस्य साङ्कर्यं भविष्यति अनन्तरमपि समाजे तत्र समरोऽपि भवेत् यदि तत्र द्वैतसम्प्रदाये वा विशिष्टाद्वैतसम्प्रदाये वा कश्चन तुरुष्कस्य यदि पञ्चसंस्कारादयः कृत्वा क्रियते चेत् महान् कलहः सञ्जायते समाजे अत एव धीरा एव कर्तुं शक्नोति स्पिरिचुवल् करेज् इति उच्यते किल आध्यात्मिके स्थैर्यं धैर्यं च येषु वर्तते तादृशाः शक्तिसम्पन्नाः न केवलं ज्ञानसम्पन्नाः ते एव अन्येषां परिवर्तनं अन्येषां परिवर्तनं मार्गदर्शनं समाजे ते एव कर्तुं शक्नुवन्ति यदि अन्यपुरुषाः एव कुर्वन्ति चेत् ते सर्वे शिरोहीना भवेयुः झटिति अत एव ये तादृशाः सन्ति तादृशानामेव बोधनं कार्यम् अनन्तरं संस्कृति संस्कृत चरित्र ऐतिहासिक दृढीकरण एवं खण्डन इति वाक्यार्थसभायाः प्रयोजनं षड् विद्यते एतादृशेषु सभामण्डपेषु एव संस्कृतं संस्कृतध्वनिः श्रूयते इति एतैः कथितं ये तत्र संस्कृते वक्तारः सन्ति तादृशानामपि यदि मनसि वा आदर्शं दृष्ट्वा वा स्वच्छायां दृष्ट्वा एव वक्तुं ते प्रयतमानाः बहवः सन्ति अभ्यासाय वा भाषायाः वर्धनाय वा भाषायाः शोभायाः अधिवर्धनाय वा तैः साकं तत्र व्यवहर्तुमपि जनाः न सिद्धाः सन्ति संस्कृते ये पठन्तः सन्ति तादृशानामेव एवं विद्यते आङ्ग्लभाषायां वा संस्कृतभाषायां वा विलिखन्तु इति अत एव मया कथितं कस्मिंश्चित् सम्मेलने भाषा अनुवादमाध्यमेनैव संस्कृतस्य तत्र विनष्टं सञ्जातं संस्कृतभाषा तु विनष्टा समभवत् अनुवादभागेन किञ्चित् गीता पठितव्यं चेत् गीता पठितव्या गीताज्ञानं सम्पादितव्यं चेत् तत् सर्वत्र सर्वासु भाषासु लभ्यते किल आङ्ग्लभाषायां पठेम नो चेत् आन्ध्रभाषायां पठेम इति तत्र अलक्ष्यभावेन एव संस्कृतस्य अलक्ष्यीकरणं निर्लक्ष्यीकरणं सञ्जातम् अत एव अनुवादेन यदि केचन जनाः संस्कृतभाषायाः माहात्म्यं विज्ञाय समग्रवास्तविकरसं तत्र स्वीकर्तुकामाः संस्कृतभाषायामेव अस्माभिः भाष्यादयः पठितव्याः इति न कोऽपि तत्र प्रवर्तेत बहवः जनाः ते सर्वे यदि अन्यासु भाषासु उपलभ्यन्ते किल किमर्थं संस्कृतं पठेम इति संस्कृतविषये सर्वे संस्कृतं दूरीकृतवन्तः अत एव संस्कृतभाषायाः प्रचारः विद्वत्सभाद्वारा वाक्यार्थसभाद्वारा सञ्जायते अनन्तरम् अस्माकं संस्कृतिः कथम् आसीत् एतैः कथितं प्रतिगृहे सर्वे विद्यमानाः सामान्यजनाः अपि उत्कृष्टं विषयमेव विचिन्त्यमानाः तत्त्वार्थविचिन्तनतत्पराः
तत्र ते आसन् इति एते कथितवन्तः अस्माकं संस्कृतिः कथम् आसीत् इति ज्ञातव्यं चेत् इयं सभा वारं वारम् अस्माभिः सञ्चालितव्या अनन्तरम् अस्माकं चरित्र इतिहासविषयाणाम् अवगमनाय अपि अनन्तरं तस्य तस्य मार्ग अनुयायीनां तत्तद्विषये अनुयायिनां विषये दृढीकरणं ये तत्र केवलं नाममात्रेण सत्कारयोग्या एव सन्ति तादृशानां विषये सद्गुणसम्पत्तिः तत्र स्थापितव्या चेत् दृढीकरणाय तेषां तेषां मतानां वास्तविकतत्त्वानां प्रतिपादनं बोधनं विस्तारादिकार्यक्रमाः अस्माभिः सञ्चालितव्याः अनन्तरं किञ्चित् वच्मि यदि तत्र गृहे न कोऽपि अस्ति चेत् गृहं तु तत्र मूषिकाणां ऊर्णनाभिप्रभृतीनाम् आलयो भवेत् अनन्तरं संवत्सरानन्तरं तत् पैशाचभूतप्रेतानामपि आलयो भवेत् एवं वास्तविक अद्वैतद्वैतवेदान्त सयोग्यमतानां प्रचारः न क्रियते चेत् तत् कुमतानां विमतानाम् आलयो भवेत् समाजः इति विषयः अत एव सस्यस्य अभावे यथा कक्षाणां प्रसरस्तम्भात्मकानां कक्षाणां प्रजननं वृद्धिश्च सञ्जायते कृषिक्षेत्रे तद्वत् समाजेपि समाजक्षेत्रेपि एतादृशानां वेदवैदिकन्यायानुगुणन्यायानुरूपस्वरूपानुरूपमार्गाणाम् अभावे विमतानां कुमतानां अवैदिकानां दूरीकार्याणां मतानां प्राबल्यं प्रवृद्धिः सञ्जायते अधुना तु जायमानः विद्यते किल तेषां खण्डनाय सत्यमतानां प्रकटीकरणम् अस्माभिः कार्यम् इति अनेन कारणेनैव अस्माभिः वाक्यार्थसभा अत्र सञ्चालिता अत एव इतः परं यद्यद् तत्र भाषितमस्ति यद्यत् तत्र व्याख्यातमस्ति सर्वेषां विषयाणां समग्रप्रकाशनं भवेत् एवं तत्र चलनछायागृहिणी अत्र संस्थापिता यद्वारा तत्र गृह्यते परन्तु शब्दमात्रेण श्रुत्वा तावती तितीक्षा तु अधुना तु नास्ति सर्वे तत्र धावन्तः सन्ति किल पद्भ्यां पद्भ्यां यः गच्छति न कोऽपि गच्छति पद्भ्याम् अधुना तु सर्वे तत्र प्लवन्तः सन्ति अत एव तादृशे अस्मिन् घोरे कलियुगे यदि तत्र प्रकाशनरूपेण आङ्ग्लभाषायामपि विलिख्य तस्यां संस्कृतभाषायामपि विलिख्य किं तत्र उक्तं किं वक्तव्यं तस्मिन् विषये भवताम् अभिप्रायादिकं अभिप्रायादिकं भवन्तः विवर्णयन्तु वदन्तु इत्यादिकं तेषामपि कश्चन यदि भागः दीयते तेषामपि तत्र प्रोत्साहनकरौ तत् भवति कार्यक्रमः इतः परम् एवं भवतु इति सम्प्रार्थ्य इतः परम् अस्माकं संस्थाद्वारा यदि मासिककार्यक्रमः इतः परं तत् साप्ताहिककार्यक्रमो वा दैनिककार्यक्रमो वा तत् शनैः शनैः अस्माभिः परिकल्प्य भगवतः विष्णोः सत्यसङ्कल्पस्य अनुग्रहकटाक्षेण गुरोः कटाक्षेण च प्रभविष्यति इत्युक्त्वा चेतनानां सर्वेषां भक्तानां हृत्सु भ्रममाणं रमया रममाणं हरिं पुरुषोत्तमं स्मृत्वा नत्वा विरमामः नारायण नारायण।